प्रधानमंत्री श्री मोदी अद्य राज्यानां पर्यावरणमन्त्रिणां राष्ट्रियं सम्मेलनं समुद्घाटयिष्यति। गुजरातस्य एकतानगरे समायोक्ष्यमाणं कार्यक्रमम् आभासीयमाध्यमेन सम्बोधयिष्यति श्री मोदी। सुष्ठु नीतिनिर्माणे केन्द्रराज्यप्रशासनानां मध्ये सुदृढसामञ्जस्य स्थापनं सम्मेलनस्य अस्ति उद्देश्यम्। केन्द्रीय गृहमंत्री अमित शाह अद्यारभ्य बिहारस्य यात्रायै गच्छति। द्विदिवसीय यात्रावधौ गृहमंत्री पूर्णियायां जनभावना जनसभां सम्बोधयिष्यति। किशनगंजे च दलस्य पदाधिकारिभिः साकम् उपवेशनं समाचरिष्यति। अमित शाहस्य यात्रेयं राज्यस्य परिवर्तितराजनीतिकस्थित्यां महत्वपूर्णा भविष्यति। उत्तरप्रदेशे वृष्ट्याधिक्येन जनजीवनं दुष्प्रभावितम्। वृष्टिकारणेन नोएडा समेत्य नैकेषु स्थानेषु विद्यालयाः पिहिताः। मुख्यमंत्री योगी आदित्यनाथः जलौघ दुष्प्रभावितानां क्षेत्राणां वायवीयं सर्वेक्षणं करिष्यति। दिल्ल्यां चापि गतदिनात् अनवरतं वृष्टिः, जनाः सन्ति दुष्प्रभाविताः। यूक्रेनस्य चतुक्षेत्रेभ्यः रूसस्य अद्य जनमतसंग्रहः। यूक्रेनस्य राष्ट्रपतिः जेलेन्स्की रूसस्य नूतन सैन्याभियानं सूचितवान् तदीय सेनायाः पतनकारणरूपम्। संयुक्तराष्ट्रे विश्वस्य नेतॄणाम् आह्वानं। यूक्रेन देशे मानवाधिकाराणाम् उल्लङ्घनाय मॉस्को उत्तरदायित्वं निभालयेत्। विदेशमन्त्री एस जयशंकरः यूक्रेन संकटस्य त्वरा समाधाने बलं दत्तवान्। नागपुरे भारतम् ऑस्ट्रेलिया देशं चान्तरा 20-20 स्पर्धा अद्य। श्रृङ्खलायां समस्थितित्वं प्राप्तुं क्रीडिष्यति भारतीयं दलम्। कन्दुकक्षेपकः बुमराहः स्पर्धायां खेलिष्यति इति सम्भावना। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य पर्यावरणमन्त्रिणां राष्ट्रियं सम्मेलनम् उद्घाटयिष्यति। अत्रान्तरे सः दृश्यश्रव्यसंवादतन्त्रप्रणालिकया समारोहम् अपि सम्बोधयिष्यति। सहकारी संघवादपरायाः भावनायाः समुन्नत्यर्थं द्विदिनात्मकम् एतत् सम्मेलनं गुजरातस्य एकतानगरे आयोज्यमानम् अस्ति। सम्मेलनस्य उद्देश्यं सुष्ठु नीतिनिर्माणे केन्द्रराज्यप्रशासनानां मध्ये इतोपि अधिकं सामञ्जस्य स्थापनम् अस्ति। अवधेयं यत् अस्मिन् सम्मेलने 6 विषयगतसत्राणि आयोजयिष्यन्ते। प्रधानमंत्री श्री मोदी सहकारी संघवादस्य समेधने सर्वदा एव बलं प्रदत्तवान्। प्रधानमंत्री टीम इंडिया अर्थात् भारत समूह भावनया सह देशस्य विकासयात्रां समुन्नेतुं सविशेषं बलं यच्छति। शुक्रवासरे राज्यानां पर्यावरणमन्त्रिणां सम्मेलने प्रधानमन्त्रिणः मोदिनः सम्बोधनम् अस्याः दिशि बृहत्तमः पदक्षेपः वर्तते। एतस्मिन्नेव क्रमे पूर्वं प्रधानमन्त्रिणा सितम्बर मासस्य 10 दिनाङ्के केन्द्रराज्यविज्ञान कॉन्क्लेव इत्यस्य आभासीयमाध्यमेन समुद्घाटनं कृतम्। अपि च अगस्त मासस्य 25 दिनाङ्के सर्वेषां राज्यानां केन्द्रशासितप्रदेशानां च श्रममन्त्रिणां सम्मेलनं सम्बोधितम्। जून मासस्य 16 दिनाङ्के प्रधानमन्त्रिणा धर्मशालायां मुख्यसचिवानां द्विदिवसीयं राष्ट्रियं सम्मेलनं समुद्बोधितम्। एप्रिल मासस्य 30 दिनाङ्के च प्रधानमन्त्रिणा राज्यानां मुख्यमन्त्रिणां सर्वोच्चन्यायालयस्य मुख्यन्यायाधीशानां संयुक्तसम्मेलनस्य उद्घाटनं कृतम्। अपि च कोरोनाकाले श्रीमोदिना मन्त्रिमण्डलेन साकम् अनवरतं स्थितेः समीक्षा अपि कृता। केन्द्रीयः गृहमन्त्री अमित शाहः अद्य आरभ्य द्विदिनात्मकीं यात्राम् उद्दिश्य बिहारं गमिष्यति। अमित शाहः तत्र पूर्णिया किशनगंजयोः आयोजयिष्यमाणेषु विभिन्नेषु कार्यक्रमेषु सहभागं करिष्यति। ध्येयं यत् मुख्यमन्त्रिणः नीतीशकुमार नेतृत्वयुतस्य जनतादल यूनाइटेड दलस्य भारतीय जनता पार्टी इति दलत्यागानन्तरं अमित शाहस्य इयं प्रथमा बिहारयात्रा भविष्यति।
गृहमन्त्री अद्य पूर्णियायाः रङ्गभूमिप्राङ्गणे जनभावना यात्रां सम्बोधयिष्यति। बिहारभाजपाध्यक्षः सञ्जय जायसवालः उक्तवान् यत् अमितशाहस्य इयं यात्रा राज्ये परिवर्तिनी राजनीतिकस्थितौ महत्त्वपूर्णा अस्ति। गृहमन्त्री अमितशाहः किशनगञ्जे दलस्य पदाधिकारिभिः समं मन्त्रणां चापि करिष्यति। उत्तरप्रदेशे वृष्ट्याधिक्येन सामान्यं जनजीवनं पर्याकुलितं सञ्जातम्। वर्षासम्बद्धासु घटनासु नैके जनाः मृताः। राज्यस्य अनेकेषु जनपदेषु अद्य 12 कक्षां यावत् विद्यालयाः पिहिताः सन्ति। मुख्यमंत्री योगी आदित्यनाथः जलौघप्रभावितानां क्षेत्राणां वायवीयं सर्वेक्षणं करिष्यति। दिल्ली, नोएडा, गुरुग्राम, गाजियाबादं समेत्य समीपवर्तिषु क्षेत्रेषु अनवरतं वृष्टिपातः भवति। ऋतुविज्ञानविभागेन अद्यापि नैकेषु स्थलेषु वृष्टेः सम्भावना प्रकटिता अस्ति। अवधेयं यत् गतदिने आदिवसं मेघाच्छादितं गगनं दृष्टिं गतम्। दिल्लीं समेत्य तत्समीपवर्तिषु स्थलेषु गतदिनात् जायमानेन अनवरतं वृष्टिपातेन जनजीवनं पर्याकुलितमस्ति। मार्गाः जलभरिताः सन्ति, अथ गन्त्रीणां दीर्घा पङ्क्तिः यातायाते अवरोधस्थितिम् उत्पादयति। यूक्रेनस्य 4 क्षेत्रेभ्यः अद्य प्रभृति रूसे जनमतसंग्रहः समारभते। दोनेत्स्क, लुहान्स्क, खेर्सोन् स्थलेषु अथ आंशिकरूपेण रूसस्य नियन्त्रणाधीने जापोरिजिया क्षेत्रे मतदानानि आयोजयिष्यन्ते। रूस नियन्त्रितस्य यूक्रेनस्य पूर्वीय दक्षिणवर्ति क्षेत्राणि रूसस्य अभिन्नभागत्वेन भवितुं जनमतसंग्रहायोजनस्य घोषणां कृतवन्ति आसन्। तत्रैव रूसदेशः जनमतसंग्रहपरिणामेभ्यः मान्यतां नैव प्रदास्यति इति उद्घुष्टवान्। संयुक्तराष्ट्रे विश्वस्य नेतारः आह्वानं कृतवन्तः यत् यूक्रेनदेशे मानवाधिकाराणाम् उल्लङ्घनाय मास्को उत्तरदायित्वं निभालयेत्। संयुक्तराष्ट्रे एतदनन्तरं तत्र संयुक्तराष्ट्रे श्री जयशंकरः भारते आतंकिनां परित्राणप्रयासः अपि आलोचितवान्। संयुक्तराष्ट्रे यूक्रेन स्थितौ आयोजिते चर्चावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः कथितवान् यत् आतंकिनां संरक्षणस्य प्रयासाः न विधेयाः। राजनीतिककारणेन आतंकिनां संरक्षणं तेन अनुचितं प्रतिपादितम्। विदेशमन्त्री एतदपि उक्तवान् यत् यूक्रेन संकटस्य त्वरा समाधानं भवितव्यम्। युगपदेव विदेशमन्त्रिणा यूक्रेन प्रकरणे भारतस्य शान्तिपूर्णं समाधानं पुनरुदीरितम्। जापान is to end this conflict in Ukraine and return to the negotiating table. This council is the most powerful contemporary symbol of diplomacy. It must continue to live up to its purpose. The global order that we all subscribe to is based on international law, UN Charter, and respect for the territorial integrity and sovereignty of all states. These principles, too, must be upheld without exception. जापानस्य दिवंगत प्रधानमन्त्रिणः शिंजो आबे इत्येतस्य राजकीये अन्तिमसंस्कारे सहभागितां कर्तुं प्रधानमन्त्री नरेन्द्र मोदी सितंबर मासस्य 27 दिनाङ्के जापानदेशं गमिष्यति। विदेशमन्त्रालयेन प्रतिपादितं यत् यात्रावधौ प्रधानमन्त्री मोदी जापानस्य स्वकीयसमकक्षेण फुमियो किशिदा इत्यनेन समं द्विपक्षीयवार्ताः अपि समाचरिष्यति। Prime Minister Shri Narendra Modi will visit Japan on 27 September 2022 to attend the state funeral of former Japanese Prime Minister Shinzo Abe. Prime Minister will separately meet the Prime Minister of Japan, His Excellency Mr. Fumio Kishida, during the visit. ब्रिटेन देशे भारतीय समुदायम् आलक्ष्य आक्रमणप्रकरणे भारतेन कार्याचरणम् अभियाचितम् अस्ति। विदेशमन्त्रालयस्य प्रवक्ता उक्तवान् यत् विदेशमन्त्री एस जयशंकरः ब्रिटेन देशस्य विदेशमन्त्रिणा समं वार्तां कृत्वा भारतीयसमुदायस्य सुरक्षाप्रकरणं समुत्थापितवान्। Developments or activities in Leicester as well as in Birmingham. You would have seen the statement issued by our High Commission in London condemning the violence.
Our High Commission continues to be in touch with the UK side. We are in touch with the diplomatic as well as the security authorities to prevent further attack and take action against the perpetrators. That has been our repeated request, to prevent these attacks and take action. You would have also seen that during his meeting yesterday in New York, External Affairs Minister raised this issue with his counterpart from the UK. विदेश मंत्रालयस्य प्रवक्ता अरिन्दम बागची सूचितवान् यत् प्रौद्योगिकी समवायाः थाईलैण्डे वृत्त्यवसरप्रदानव्याजेन भारतीयकर्मकराणां नियुक्तिं कुर्वन्ति, पश्चाच्च म्यांमार नयन्ति। अस्माकं प्रयासैः कतिपयजनानां संरक्षणे सफलता समधिगता अस्ति। Some fraudulent IT companies, actually, they appear to be engaged in digital scamming and forged crypto activities, and they seem to be operating through agents in Dubai, Bangkok in India, are recruiting Indian workers on the pretext of employment opportunities in Thailand. Unfortunately, these workers are then taken illegally across the border into the Myawaddy area of Myanmar, and that area, as you know, is difficult to access due to the local security situation. Nevertheless, thanks to the efforts of our missions in Yangon and in Myanmar and in Thailand, we have been able to facilitate the rescue of some of these victims from captivity or forced labor, and we are trying to help others. ऑस्ट्रेलिया दलं विरुद्ध्य T20 स्पर्धा श्रृंखलायाः प्रथमस्पर्धायां पराजयं सम्मुखीकुर्वत् भारतीयदलम् अधुना काठिन्यम् अनुभवेत्। अद्य सायं 7:00 नागपुरस्य विदर्भ क्रिकेट एसोसिएशन क्रीडाङ्गणे भारत ऑस्ट्रेलिया दलयोः मिथः द्वितीया 20-20 क्रिकेट क्रीडा भविष्यति। नागपुरं 3 वर्षेषु प्रथमवारम् अन्ताराष्ट्रियस्पर्धायाः आयोजनं कुर्वद् अस्ति। क्रीडात्रयस्य श्रृंखलायाः प्रथमायां क्रीडायाम् ऑस्ट्रेलिया दलेन भारतं चतुस्तोभहानिपुरस्सरं पराजित्य 1-0 इत्यनेन अग्रेसरत्वम् अर्जितम्। ध्यातव्यमस्ति एतस्यां स्थितौ भारतीयदलाय नागपुरे क्रीडिष्यमाना एषा स्पर्धा कथमपि जेतव्या इति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।